Oh, oh, oh. Pronounced to the Lord, pronounced to all the Mahatmas in this prep session of Gita Chapter 1. Awesome to see you, Arjuna, Veera. Excellent. Okay, so first we will do it with Ira. So everybody else will be first 10 mantras. Okay. Come on, Ira, you can start now. ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुनोत्सादयोगः। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव कुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवान् युयुधानो विधानो विराटश्च पदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च समौजाश्च नरमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अश्वत्थामा अस्माकं शिष्टाये अश्वत्थामा कामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूराः वदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे शस्त्र युद्धशारदाः again नाना शस्त्र शस्त्रप्रहरणाः सर्वे you should say full baby नाना शस्त्र प्रहरणाः नानाशस्त्रप्रहरणाः सर्वे युद्धशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् तव शिष्येण शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च परश्च महारथः धृष्टकेतुश्च शिराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः कुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् शारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च काशीराजश्च वीर्यवान् नायक मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च पश्च समितिञ्जयः अश्वत्थामा निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान्
यथा मन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो ताम् पश्येतां पाण्डुपुत्राणाम् आचार्यं हतीं च मूम् व्यूढान् द्रुपदपुत्रेण आचार्यम् उपसंगम्य आचार्यम् आचार्यम् उपसंगम्य आचार्योपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् जैभ्यश्च दैव्यश्च नरपुङ्गवः यथा मन्युश्च विक्रान्तः द्रौपदेयाश्च उत्तमौजाश्च सर्व एव महारथाः अस्माकं excellent, well done, perfect, excellent. Keep it up, keep practicing. So I'll see you again. Okay, Arjun has to go somewhere. Arjun is raising hand. Okay, right. Arjun is 1 to 25. Nab is 1 to 20, right? Okay, so now all of us, we finish 1 to 10. Now we will do revision of 11 to 20. Come over now. Saghosho. सघोषो धार्तराष्ट्राणाम् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयन्तु Ghosha. सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो मदर्थे मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः Viratascha. सात्यकिश्च पराजितः Another one. विराटश्च We said it the other day, right? Yuyudhano. युयुधानो One is Yuyudhano Viratascha and one is Dhrishtadyumno Viratascha. Okay. Yuyudhano Viratascha is number 4 and Dhrishtadyumno Viratascha is number 70. Don't forget. Don't forget. Again. Viratascha. number 4 or number 17 Number 4. श्च नो विराटश्च यतिश्चापराजितः Yuyudhano Viratascha you said, right? Then विराटश्च Yuyudhano Viratascha. तश्च महारथः Correct. So never rush. Say in a small, slow tune and borrow the time of thinking. So when we rush, then we come and pause. But when we have to think, we can still open our mouth. And, that's a trick that you slow down all the pronunciations. But in the mind, you are thinking. Yuyudhano. युयुधानो विराटश्च द्रुपदश्च महारथः Draupadeyascha. number 6 or number 18 6. 6 Saubhadro. भद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोधद्विजोत्तमा Number 18, Draupadeyascha. सर्वशः पृथिवीपते महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणाम् हृदयानि व्यदारयत् नभश्च Pravritte. प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः Asmakam.
अस्माकं तु विशिष्टाये तान् निबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् पुत्रो कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च घोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सौमदत्तिस्तथैव च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्र ततः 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 two are there 13 I and don't 14 remember. okay 13 and 14 tatash ततः शङ्खाश्च भैर्यश्च this is number 13 this is number 13 now another 14 tatash ततैर्हयैर्युक्ते now you will remember महति right so they will not give the visarga pronunciation and say tatash they will say tataha so then we will only have to remember and say okay tataha is tatash shankhascha tatash shvete because in chanting the visarga pronunciation is shakara because the next word is shveta and shankha so the word is not tatash the word is tataha okay so tataha number 13 or number 4 number 14 ततः श्वेतैर्हयैर्युक्ते अतिस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः shankhan dadhmau खन्दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणमानकगोमुखाः well done well done well done so now these 4 points you remember what is in verse number 4 and 17 what is in 6 and 18 what is 13 14 when you ask that means they assume that you know so you have to immediately begin if they say number 4 then you can't think otherwise it appears you have memorized the question but not prepared the answer okay so that what spontaneity you are asking that spontaneity the answer should also come okay well done see Arjun has till 25 so 1 to 25 you needn't answer but when he's going to answer 1 to 20 that you can try whether you are able to do that or not okay so don't go once Arjun finishes then both of you can go because after that we are going little higher okay Arjun you can unmute yourself yes let us begin अपर्याप्तम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य अनन्तविजयम् अनन्तविजयौ राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च मदर्थे अगेन् मदर्थे मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्विदमे शङ्खान् दध्मुः शङ्खान् दद्मौ प्रतापवान् शङ्खान् दध्मुः not दध्मौ शङ्खान् दद्मुः correct पृथक् correct again सघोषो शङ्खान् दध्मुः again start शङ्खान् दध्मुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि what happens when you व्यदारय close your lips with your hand right the judges don't
see your lip movement. Your hand, you should never close your mouth because you will not get your marks. Judges should see your lip movements. You should hold it down. Okay. Continue. तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् दृष्ट्वा अथ व्यवस्थितान् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते तनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः स्युहनादौ विनद्योजैः द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः another one द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्राश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् विराटश्च Which one? 4 or 17? 17 विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते number 4 युयुधानो विराटश्च युयुधानो ध power नो विराटश्च धृपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् स्थापयित्वा स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वे प्रमुखतः ख महाप्राण द्रोणप्रमुखतः सर्वेषां च महीक्षितां so you will have to come out of the habit of covering the mouth. Don't rest yourself. उवाच पार्थ पश्येतां उवाच पार्थ पश्येतान् समवेतान् कुरुनिति Senayor Which one? options you give me 24 or 21? 21 सेनयोरुभयोर्मध्ये रथौ स्थापयमेच्युत यावदेदानिरीक्षेऽहं योद्धुकामानवस्थितान् 24 and 24 सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरुनिति उवाच पार्थ पश्येतान् समवेतान् कुरुनिति. For competition, in what speed you're going to say in front of the judge? Just say me first 5 shlokas. Start from Dharmakshetre. Now this is a competition. How you are going to stand and how you are going to hold your hands and how you are going to hold your face. Tell me. Quick. ओम परमात्मने नमः. अथ प्रथमोऽध्यायः अर्जुन विषादयोगः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय. संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् Sanjay Uvacha. दृष्ट्वा. Which one? The two? No. You're saying Drishtva. It is Drishtva. It is not Dha. It is Alpa Prana. Drishtva tu Pandavanikam.
पाण्डवानीकं व्यूढं दुर्योधनस्तदा Dhana, Duryodhana, Dha Mahaprana power. आचार्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता So अत्र this verse शूर number 3 was slowed down. So this much slow you should say. You should not run. So while you're practicing now, you practice slow chanting. Okay, well done. You've memorized good. Sometimes the Mahaprana is going. Now only speed control should come. Hand, position, and some cheerful face also should come. Okay. Now how you're going to stand and chant? Let me see. And with what speed? Yes, Arjun, well done. Okay. And what volume and what speed? I'm checking the speed in front of judges. How you all are going to do? Dharmakshetra. Okay. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा Good. आचार्य Speed is good. So now Arjun and Nab, where Arjun is there? Okay. So you both have to look into the eyes of judges. Face, keep very clear. Don't strain the eyes, forehead, as if you're remembering. Don't make the gaze up here and there, eyes rolling, as if to remember. Continuous eye contact to the judges. If there are 3 judges, to 3 of them, you have to rotate your neck and see. Okay? And try to stand in front of mirror and bear a smile, small smile while you're chanting. Dharmakshetre kurukshetre samavetaयुयुत्सवः mamakaः pandavaश्चैव. One alphabet has to be loud and clear. Kimakurvata Sanjaya Sanjaya Uvacha Drishtva tu Pandavanikam Vyudhan Duryodhanastada. See, I'm looking at both of you alternately. I've not changed my facial expression, but in my mind, I am thinking. My thinking is not shown to anybody. It's my personal thing. Outside, we are very calm. It has to be like that. You, by mistake also, the eyes should not go here and there, not to show you are thinking. And if you pause, like say, dharma, kshetre, now I'm not remembering, not to say, and turn the eye. Dharma, kshetre. I maintain my smile, I keep the eye contact, but I'm not doing this. Then I'll remember what I have to do in my mind, and same smile I continue Kurukshetra. Okay. So if at all you think you are forgetting or something, don't bring that thought. Just maintain that smile. When you are that calm, that automatically surfaces up in the chanting. But for that, you have to practice at home. It automatically won't happen in front of the judges. In front of the judges, you will go in this speed only, at what speed you all are chanting. So stand in front of the mirror, look into your own eyes in the mirror as if you are in the mirror, the judge, and you bear a smile and you watch what is your speed and how cool you are. The forehead is not stretched, the eyes are not stretched, face is, very clear like this. Okay. So now these next 2-3 days only we have. So all this calmness practice also should happen. Okay. Run, kids, run. Now the adults, they are going to do from 25 to rest of the chapter. Hari Om. Hari Om, ma'am. Hari Om, my dear. Okay, let us go ahead. So till what you all have memorized now today? 40. 40? 42, but little bit, but until 40 is okay. Up to 40 is okay. For you, Padmini ji? Until 47, I try to. Oh,
Awesome, awesome, awesome. Let us start. Okay. So we will do with Alkaji first. She has memorized all 47. So y'all will get into, till 40, it will be, when I'm asking here and there, it will be a revision for you. Okay, Alkaji, let us start. Drishtve mau. दृष्ट्वेमौ स्वजनं कृष्ण युयुत्सुं समुपस्थितम् आचार्याः दृष्ट्वेमौ स्वजनं कृष्ण युयुत्सुं समुपस्थितम् Sidanti. सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नो आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः आचार्याः पितरः पुत्राः आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालासम्बन्धिनस्तथा एतान्नः येषामर्थे काङ्क्षितं नः So किं भोगैर्जीवितेन वा किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च त इमे भोगः not राज्यं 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 भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः स्वजनमाहवे हत्वा स्वजनमाहवे नकांक्षे ओके 30th one ओके नकांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथन्नज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं
धार्तराष्ट्रान् स्वबान्धवान् स्वजनं नरके नियतं नरके नियतं वासः नरके नियतं वासः भवतीत्यनुशुश्रुमा am I right? नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत् पापं कर्तुं व्यवसिता वयम् शस्त्रपाणयः शस्त्रपाणयः धार्तराष्ट्रा रणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः धर्मे नष्टे उत्सन्न oh, it's the other one. Okay. Kuladharmascha shashvataha utsanna kuladharmanam manushyanam janardana. The other one was Kuladharma Sanatanaha. For that Okay. dharme nashte. Okay. Kuladharma Sanatanaha dharme nashte. Kuladharma Shashwataha Utsanna Kuladharmana. Utsanna. Okay. Utsanna kuladharmanam manushyanam janardana narake niyatam vasaha. Pradushyanti Kulastriyaha. स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानान् कुलस्य च पतन्ति पितरो हि भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र Good. We need just polishing. Memorizing part is over. Polishing is needed. But now with both of them, you can see up till 40 how you are. Okay, Ramya ji, let's start with you. Tvakchaiva paridahyate. Vakchaiva paridhyate na cha shaknomyavastatum vasthatum भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च पापमेवाश्रयेदस्मान् तत् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनौ हि कथं न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमौ स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद् मित्रद्रोहे कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्. Sorry, you were correct. Kulakshay Kritam Dosham Prapashyadhir Janardana, because it was after the Papa Dasman Nivarti. So both 38 and 39, they have that same line, verse, same pada, Kulakshaya Kritam Dosham. So if you are saying after Papa Dasman Nivartitum, it is Prapashyadhir Janardana. If you are saying after Lobhopata Chetasa, then it is Mitra Drohe Chakra. So you were correct. We'll start again. Papa Dasman. पापादस्मान्निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन
कतज्ञेय Prapashyadhirjanardana. So now kulakshaya krutam dosham. Then न kulakshaye. कुलक्ष्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोभिभवत् Adharmo's dha. अधर्मोभिभवत्युत अधर्माभिभवत् Vaat. कृष्ण अधर्माभिभवत् कृष्ण Adharmabhi. All the Mahapranas. धर्माभिभवत् कृष्ण Bhavat. Ki matra. अधर्मा Adharmabhibhavat. Oh, the earlier is Bhavatyuta. This is Bhavat. Okay. I was thinking the same word. Okay. I quickly tried to memorize. Adharma Bhibavat Krishna Pradushyanti Kulashchaya Kulastriyaha. Striyaha Strishu Drishteshu Dushta. Strishu dushtasu. Okay. Shrishu Dushtasu Vashneya Jayate Karna Sankara. Good, good. You have done. You have done 41st, but we'll come back to your portion. Bhoga sukhani cha. Rajyam Bhoga Sukhani cha Taimeva Stitha Yuddhe. Taime vasthita. Oh, Taimeva Sthita Yuddhe. Oh. Taimeva Sthita Pranam styaktva. Dhanani cha. Okay. Then what is this? Yo. Pranam Styaktva Dhanani cha. Oh, I forgot. I lost the order. Acharya. Why? Acharya Pitaraf Putraha. Tathaiva cha. पितामहाः मातुला श्वशुराः पौत्राः शाला सम्बन्धिनस्तत् Good, good. It's done actually, but you will need some more. We will have to. Actually, you three can also meet when you have time and ask each other and prepare. That is also another way to practice. And otherwise, make a bowl, put all the chits, and you only keep picking it up and checking. That is, it's like a must. Even I did till the time I was participating. Every time I have written. When you write it, then only that stays. Okay, Padmini, let us start with you. Dhartarashtran swabandhavan. धातराष्ट्रान् स्वबान्धवान् सुखिनः No. Dhartarashtra, should come. Swabandhavan, should धातराष्ट्रान् स्वबान्धवान् Bandhano, bandhavan. बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यामि विपरीतानि Pashyanti, yadyapyetena pashyanti. यद्यप्येते पश्यन्ति Lobhopahata. चेतसः कुलक्षयकृतं Lobhopahata. चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् Mitradrohe, one dvitva is there. मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन Gandivam. गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं बृहतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव Bhogairjivitena va. भोगैर्जीवितेन वा Bhogai, no. Bhogair. भोगैर्जीवि Not bhogai.
भो महाप्राण गल्प प्राण भो गैर भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः येषामर्थे ख महाप्राण येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च not bogha भोगा bhoga भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च संबंधिनस्तथा सम्बन्धिनस्तदा संबंधिनस्तथा शाला संबंधिनस्तथा मातुला स्वशुराः पौत्राः हाँ ओके कंटिन्यू मातुरा शुशुला पौत्राः स्वशुराः पौत्राः शाला शाला सम्बन्धिनस्तथा हम्म, एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन so dhana no madhusudan the is alpa prana मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किन्नु मही कृते mahi krite मही कृते hmm. निहत्य धातराष्ट्राणां हृदयानि निहत्य व्यधाय धातराष्ट्राणां नो निहत्य धातराष्ट्राण्णः निहत्य धातराष्ट्रान्नः का प्रीतिः सा जनार्दन क्या का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन पापमेवाच्छ्रेये तस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् बान्ध बान्ध बान्धवान् not dha ba alpa prana बान्धवान् the no the bandhavan बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव आचार्यान् आचार्याः पितरः आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा हत ano ta ha ta alpa prana tha mahaprana सखींस्तथा श्वशुरान् पशुरान् सुहृदश्चैव सेनयोरुभयोरपि उभ महाप्राण उभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया memorizing part is there but pronunciation that is the thing. Okay, so now what we are going to do, we are going to chant the whole chapter, but we are going to do one verse only. Okay, means there will be more practice. You can keep the book open if you want. So we will start like Alkaji first one, second one Ramya ji, third one Padmini ji, then 4, 5, 6 same rotation we will start full chapter. You can all three unmute and sit so that it is a continuous. ॐ श्री परमात्मने नमः अथ प्रथमोऽध्यायः अर्जुन विषाद योगः धृतराष्ट्र उवाच धृ महाप्राण धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः do a lip पाण्डवाश्च movement. Others, one person is chanting, others will do lip movement. मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा
तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। Say the first line again. Drishtaketu. धृष्टकेतुश्चेकितानः काशीराजश्च Again. वीर्यवान् Again. काशीराजश्च Okay. वीर्यवान्। So sometimes Kashi, that she should always stay Hasva. Huh? Kashi Rajascha and not Kashi Rajascha. So she should stay Hasva. Continue. युधामन्युष्य विक्रान्तः Yudha. उत्तमौ युधामन्युश्च विक्रान्तः Manyuscha. विक्रान्तः उत्तमौजाश्च वीर्यवान् Jascha. जाश्च वीर्यवान् पुरुजित् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च। ये च बहवः शूराः मदत्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य जनयन् हर्ष्यं गुरुवृधः पितामहः गुरुवृद्धः पितामहः सिंहनादौ विनद्योचैः शङ्खं दद्मः प्रतापवान्। शङ्खं दद्मुः प्रतापवान्. शङ्खं दद्मुः प्रतापवान्। शङ्खं दद्मुः no. शङ्खं दद्मौ प्रतापवान्. शङ्खं दद्मौ प्रतापवान्। No, my dear. Dadmau. दद्मौ Not dadmau. दद्मौ Dadmau. शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोधरः। अनन्तविजयो राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ।
काश्यश्च परमेश्वासः शिखण्डी च महारथः रथः न रथः Correct. Correct. You have said very nice. Good pronunciation. Good volume also. विराटश्च सात्यकिश्च पराजितः Hmm. द्रुपदो द्रौपदेयाश्च Yashcha. याश्च Hmm. द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं Dhanu. The. पृथक् Shankhan Dadmuh. शङ्खान् दद्मुः पृथक् पृथक् Good. सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् Hmm. व्यवस्थितान् युद्धार्थ नो Atha vyavasthita. दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः Good. ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता Ratham. स्थापयमेच्युता Hmm. यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे Bhartarashtrasya. दुर्बुद्धेः युद्धे No, R. प्रियचिकीर्ष No, not Durbuddheher. No, R. Bhartarashtrasya Durbuddhehe. Oh, only okay. Here there is HER is there. So I'm just No. We have opened that. Durbuddhehe. Visarga we gave. So the Re has gone. It's hey only. It's not There's no sound. No. Because we pause over there, we have opened the Sandhi. Oh, It is okay. Durbuddher. The word is Durbuddher. But we don't stop at Okay. Durbuddher because we have broken the pada. So Okay. it is Durbuddhehe. Oh, Visarga came. Instead of Ra, now Visarga came because Sandhi is open. okay. धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गूढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् Thapayitva रथोत्तमम् Rathottamam Nathamam. रथोत्तमम् No, not Thamam. Ta, Vilpa Prana. Rathottamam. Again? रथोत्तमम् No. Rathas is Tha Mahaprana. Tamam is Ta Alpa Prana. रथोत्तमम् Correct. भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यत् स्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा वशुरान् सुहृदश्चैव सेनयोरुभयोरपि Suhridashchaiva. सेनयोरुभयोरपि
तान् समीक्ष्य स कौन्तेयः No, Samiksha. Ni dirgha. तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धुनवस्थितान् Hmm. कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमौ स्वजनं कृष्ण युयुत्सुं समुपस्थितम् Hmm. सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेपथुश्च शरीरे मे रोमहर्षश्च जायते Hmm. गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे Acha मनः Satyomyavas. Ha. Mahaprana. Tum. Alpaprana. न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः Hmm. निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न Hmm. कामे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा Hmm. येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखा Not भो bogha. Bhoga. भोगा सुखानि च Hmm. त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च Hmm. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालासम्बन्धिनस्तथा Hmm. हन्तुमिच्छामि ज्ञतोऽपि No, मधुसूदन not nato. Gnato. ज्ञतो No. ज्ञतो No. Gha. Gnato. ज्ञतो No. I've Gha Mahaprana. Gha Mahaprana. Gnato. ज्ञतो No. is it No. Not nato. Gha. Gnato. ज्ञतो No. ज्ञतो Ha. ज्ञतो Ha. Yes. एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन Not ga. Gha. Gnato. ज्ञ is it No. Gha. which one घर is it घर हाँ घर का घ घ महाप्राण ज्ञतो घन ज्ञतो तो घन तो ज्ञतो हम्म ज्ञतो हम्म न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नु मही कृते निहत्य धातराष्ट्राणः का राष्ट्राण न राष्ट्रान्नः निहत्य धातराष्ट्रान्नः का प्रीतिः सा जनार्दन पाप स्याज्जनार्दन स्याज्जनार्दन प्रीतिः स्या जनार्दन स्या 1/2 ज स्याज्जनार्दन का प्रीतिः स्या जनार्दन पापमेवाश्रयेधस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनौ हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलकृतं दोषं मित्रद्रोहे च पातकम् कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन
कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत. Very good. अधर्माभिभवत् कृष्ण Bhavat no, प्र bhavat. अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रियः. स्त्रीषु चासु वार्ष्णेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च कुलज्ञानो. कुलज्ञाना. कुलज्ञाना Not jnano, it's only na. Kulagnanam kulasya cha. कुलज्ञानां कुलस्य च Hmm. पतन्ति पितरो हेषां युक्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. Good. उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम Ityanu no. Dirgha. Bhavatityanu. भवतीत्यनुशुश्रुम अहो भटमहत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः Dharta. धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्. Very good. संजय एव मुक्त्वा न ये विसर्ज्य सशरं चापं शोकसंविघ्नमानसः. One minute. If My he- I'll connection. complete. 1 minute. No, No, wait. even 1 we minute. could not hear it, Varshaji. Okay. I thought it was my connection. So you start again, Sanjay Uvacha. Sanjay We cannot उवाच hear you, Ramyaji. Oh, no, okay. Yes. संजय उवाच एव मुक्तार्जुनः सङ्ख्ये Eva muktano. Eva रथो no. Eva muktano. Where is that? Eva muktvar. एव मुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसर्ज्य सशरङ् चापं Sharang no. Sharanchapam. विसर्ज्य correct is it? Visrujya. विसृज्य सशरं चापं शोक It is not. It is a cha varga. Cha. So visrujya sasharanchapam. Not sharang. No ng. It's not Ganga's ng. It is not ka varga. It is cha varga. Sharanchapam. okay विसृज्य सशरं चापं शोकविघ्नमानसः. Okay. Last line, Padmini ji. ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः No, not yogho. Yogo. योगो नाम प्रथमोऽध्यायः Tatha Mahaprasna. अध्यायः
Good. Pranas, I'm not remembering. Mahapranas. Slowly it will come. So this is your first time, right? Yeah. We have to somewhere in life begin. So now you have begun, which is a very good thing. So we are not targeting prize. We are just targeting our memory to be there, and we just have to be in the path. We should participate because the experience increases. So next year you will be better. But if we will never start, then we will never come to know. So now only you are coming to know, okay, I'm doing, I have a Mahaprana. Otherwise, before this, you never knew that there was a Mahaprana issue. Correct. So each time there is a growth only. So not to get disappointed. There are so many people who know entire Gita by heart. So it is their journey. My journey is this. My journey is this. From this much, I have to get this much better. So that's enough. Not to worry at all. Excellent, Bandhini ji. This is brave. This is very good. You should participate. You should do it. And in whatever strength and capacity you have, you are putting your best. So that's fine. So nothing to feel small, bad, or anything about it. Because it's a journey, no? Somewhere we have to begin, right? Somewhere, no? That's it. Excellent. So those who take the journey, I'm proud of them. So that is it. Good, good. Anyway, so now, well done. Tomorrow again, we meet and at least till 44 come prepare. Okay. At least tomorrow is Thursday already. So Friday we have to complete. So tomorrow keep 44 and Friday 47. And keep on repeating while cooking, while driving. So it should be heard only on repeat mode. Otherwise, it doesn't happen. Not like 10-15 minutes in a day, you sat and you memorized, and it's not like that. It's continuous, full day, every time until that competition comes this week. These 4 or 5 days, you will have to give completely to it. Okay, let us end the session. Varsha ji, 1 minute. So tomorrow I will attend in the evening only. Tomorrow I cannot take a late lunch. And just one more thing. Today evening, Sanya also will not be able to attend the class because whatever other things we have on Sunday, we're trying to do it today evening. Okay, But no tomorrow problem. evening, we both will join. Yeah, she's well prepared, no problem. And Yeah, Thursday, thank you. tomorrow I can give how much ever time. Today I'm hard pressed of that. Today Yeah, I've got I will so come many tomorrow evening. Swamiji's classes there, Sanskrit classes there, daily Gita is there, and this new class that I started. So I've got the lineup now. Once it starts, it's going to be till night. So today is little tough, but tomorrow I have lot of time, no problem. Okay, thank you. Okay, Varsha ji. let's do the closing prayers. Oh. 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 Thank you. See you all tomorrow and happy Ram Navami. Happy Ram Navami, Varsha ji, and Padmini ji and Ramya ji. Thank you so much. See you. Happy Bye. Ram. Thank you. Thank you. Hari Om.